किंचन कर्म क्रियन्ते तन्मे मनः शुद्धकल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिब्रह्मतेन सर्वं येन यज्ञध्यायते सप्तहोता तन्मे मनः शुद्धकल्पमस्तु यस्मिन् ऋचाः सामयजुष्यस्मिन् प्रतिष्ठितार्शनाभाविवाराः यस्मिन् चितं सर्वं भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय मंदाकिनी सलिलचंदन चर्चिताय नंदीश्वर प्रथमनाथ महेश्वराय मंदार पुष्प गौ पुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरी वचनाच वृंद सूर्याय दक्षाध्वरनाशकाय श्रीनीलकंठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वसिष्ठकुम्भोद्धरगौतमार्य मुनीन्द्रदेवार्चितशेखराय चंद्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सप्तदशमे नवदशमे एकविंशतितमे त्रयोविंशतितमे पंचविंशतितमे सप्तविंशतितमे नवविंशतितमे एकत्रिंशतितमे त्रयोत्रिंशतितमे चतुरष्टोत्तमे अष्टोत्तमे द्वादशात्तमे षोडशात्तमे विंशत्यात्तमे चतुर्विंशतितमे अष्टाविंशतितमे द्वादशतमे षड्विंशतितमे चतुर्विंशतितमे चतुर्विंशतितमे अष्टचतुर्विंशतितमे वाजः च प्रसवः च बीजः च ऋतुः च सुवः च भूर्ध्वः च अग्निः च अन्तेनः च अन्त्यः च भुवनः च भुवनः च अधिपतिः च हरि ओम् ईडादेव बृहस्पति वृत्तामदानि त्याला झूम कर मोठा दिसला पाहिजे त्याला झूम दिसला पाहिजे इतरो नमदन्तु ओम शांति शांति शांति